हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः प्रत्वात्यतिष्ठद्दशां गोलां पुरुष एवेदगुं सर्वं जज्भूतं जच्छभाव्यम् उतामृतत्वस्यैषानो जजन्नेन तिरोहति एतावानस्य महिमा योज्ययं स पुरुषः पादोऽस्यभ्यस्वा भूत निपरेतादस्यामरेतं दिवि तरिपादोऽध्व उदैत पुरुषः पादोऽस्येह भवत पुनः ततो विकरं व्यकर मत्सासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अच्यार्च्यत पश्चात् भूमिमतो पुरः तत्समाजज्ञा सर्वभूतः संवरेतां परेखदाज्यं पशुस्ताचकरे वायव्य नारायण्यागराम्याश्च तसमाजज्ञा सर्वभूतरिचः सामानि जजनीरे छन्दगुंसि जजनीरे तस्माद्यदश्च समाद्यजायत तस्मादसव अजायन्त जे केचो भयादतः गावो ह जजनीरे तस्माज्जाता अजावयः तां जजन्यां बर्हिः परोक्षन् पुरुषं जातमग्रतः तेन देव अयजन्त साध्य रिखयश्च जे जतपुरुषं व्यदधुः कथिधाव्यकल्पयन् मुखान् किमस्यासीत् किं बाहु किमुरुपाद उच्येते ब्राह्मणस्य मुखमासीद्बाहु राजन्यः करितः ऊरु तदस्य दशवैश्यः पद्भ्यागुसोदरो अजायत चन्द्रमा मनसो जातश्चक्षुः श्रोत्रद्वायुश्च प्राणश्च मुख दगनिरजायत नाभ्या आसीदन्तरिक्षगुं शेषणोर्द्योः समवर्तत पद्भ्यां भूमृद्दिशः श्रोतरा तथा लोका अकल्पयन् जतपुरुषेण हविख देवा जजन्यमतन्वत वसन्तोऽस्यासि दाज्यङ्गरेखम इदमः शरद्धभिः सप्तास्यासान् परिधयसरिः सप्त समिदः करिताः देवा जजनन्तन्वान अवदनन् पुरुषं पशुं जजनेन जजनमयजन्त देव स्थाने धर्माणि प्रथमान्य सन्नः तेहन कं महिमानः सचन्तजतरपूर्वे साध्याः शान्तिदेवाः। हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिव तनूरघोरा पापकाशिनि तया नस्तन्वासन्तमया गिरिसन्ताभिचाकसेः जामिकुं गिरिसन्तहस्ते बिभ्यस्तवे शिवाङ्गिरितरतां कुरु माहिगुंसिः पुरुषं जगत। शिवेन वचसा तवा गिरिसाक्षा वधामसि यथा नः सर्वमि जगत यक्षमग्गुं सुमना असता अध्यावो चददिवकता परथमो देव्यो भिखक्क अयुंज सर्पां जाम्भयन् सर्वां तुधान्यो धराचिः पराशुभ असोजस्तामरो अरुण उत बबरुः सुमङ्गलः जे चेनग्गुं रुद्रा अभितो दीक्षसरिताः सहस्रसो वेखागुंहेड इमहे असोजो वसत्पतिनीलगरीवो विलोहितः उतैनाङ्गोपा अदर्शरन्नदर्शरन्नोदाहार्जः सदृष्टो मरेडयातिनः नमोऽस्तु नीलगरीव यसहस्राक्षायमीढुखे अतो जे अस्य सतवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमोभायो राज्ञोर्ज्यं जाश्च ते हस्त इखवः पराता भगवो भव विजयान्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशानस्य इखव आभोरस्य निखङ्गधिः जाते हेतिर्मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतक्षमयक्षमाय परिभुज परिते धन्वनो हेतिरसमान् वृणात् विश्वतः अथो ज इखोदिष्टवारे असमान्निदेहिताम् अवद्यधनिष्टग्ं सहस्राक्षसते खोधेर्निशीर्जशल्य नामुखा शिवो नः सुमना भव नमस्त आयुधायान तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धान्वने मानो महान्तमुतमानो अद्भकं मान उक्षन्त उक्षितं मानो बदेः पितरं मोतमातरं मानः प्रियस्तान्वोर्धररीरिखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो असवेखुरीरिखः मानो बीरानुदरभामिनो बधिरेह विखमन्तः सदमित्वा हवामहे। ॐ हिरण्यवर्णां हारिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये शिरमा देवी जुषतां कांसोऽस्मिता हिरण्यं प्राकारा माद्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रबद्धे अलक्ष्मीनाश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि पतसानुदन्तु मायान्तराह्याः स बाह्या अलक्ष्मी उपैतु मां देव सतां कीर्तिः समणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं दधातु मे। शुक्तिपासां मलां ज्येष्ठा अलक्ष्मीनाश्रयाम्यहम् अभूति समवृद्धिं च सर्वानुर्गुणमे गृहात् गन्धद्वारां दुराधर्षा नित्यपुष्टां करेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसा कामपूर्तिं वाचसत्यं मसीमहे। पशूनां रूपमन्यस्य मयि श्रीश्रयताम्यसः। कर्दमेन प्रजाभूतं मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपसृदन्तु श्रद्धानि चिक्ली तव समे गृहे। नित्यदेवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलं पद्ममालिनीं। चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो आवह। आद्रायः करिणीं यष्टि सुवर्णा हेममालिनीं। सूर्यां हिरण्महीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्वस्वविन्देयं पुरुषानहं। यः शुचि प्रयतो भूत्वा जिह्यादाज्यमन्वहं। सूक्तं पञ्चदशरचं च श्रीकामः सततं जपेत्। हरिः ओम्।